गायिका। का गायिका? सा गायिका। उत्तमम्। तस्याः नाम लता मंगेशकर महोदया। तस्याः नाम लता मंगेशकर महोदया। का गायिका? सा गायिका। उत्तमम्। तस्याः नाम सुब्बलक्ष्मीः। तस्याः नाम सुब्बलक्ष्मीः। का देवी? सा देवी। उत्तमम्। तस्याः नाम सरस्वती देवी। तस्याः नाम सरस्वती देवी। कस्याः नाम सरस्वती देवी? तस्याः नाम सरस्वती देवी। उत्तमम्। कस्याः नाम लक्ष्मी देवी? तस्याः नाम लक्ष्मी देवी। उत्तमम्। कस्याः नाम लक्ष्मी देवी? तस्याः नाम लक्ष्मी देवी। उत्तमम्। कस्याः नाम कल्पना चावला? तस्याः नाम कल्पना चावला। उत्तमम्। कस्याः नाम भारतमाता? तस्याः नाम भारतमाता। उत्तमम्, उत्तमम्। कस्याः नाम प्रतिभा? तस्याः नाम प्रतिभा। तस्याः नाम प्रतिभा। प्रश्नः? कस्याः नाम प्रतिभा? उत्तमम्, उत्तमम्। तस्याः नाम दुर्गादेवी। प्रश्नः? कस्याः नाम दुर्गा देवी? उत्तमम्, उत्तमम्। बालिका। तस्याः सङ्गणकम्। तस्याः सङ्गणकम्। कस्याः सङ्गणकम्? तस्याः सङ्गणकम्। उत्तमम्। तस्याः सङ्गणकम्। कस्याः मञ्जूषा? तस्याः मञ्जूषा। उत्तमम्, उत्तमम्। कस्याः उत्पीठिका? तस्याः उत्पीठिका। उत्तमम्। कस्याः करदीपः? तस्याः करदीपः। उत्तमम्। सा बालिका। कस्याः नाम सीता? तस्याः नाम सीता। कस्याः नाम सीता? तस्याः नाम सीता। तस्याः नाम राधा। प्रश्नः? कस्याः नाम राधा? भारतमाता। का भारतमाता? एषा भारतमाता। एतस्याः नाम भारतमाता। एतस्याः नाम भारतमाता। एतस्याः नाम भारतमाता। तस्याः नाम राधा। कस्याः नाम भारतमाता? एतस्याः नाम भारतमाता। कस्याः नाम सुनीता? एतस्याः नाम सुनीता। उत्तमम्। कस्याः नाम कल्पना चावला? एतस्याः नाम कल्पना चावला। उत्तमम्। कस्याः नाम लक्ष्मीदेवी? एतस्याः नाम लक्ष्मी। उत्तमम्। कस्याः नाम सरस्वती देवी? एतस्याः नाम सरस्वती देवी। कस्याः नाम धनलक्ष्मीः? एतस्याः नाम लक्ष्मीः। उत्तमम्। कस्याः नाम झांसी लक्ष्मीबाई? एतस्याः नाम झांसी लक्ष्मीबाई। उत्तमम्। एतस्याः एतस्याः का गायिका? एषा गायिका। कस्याः नाम सुब्बलक्ष्मीः? एतस्याः नाम सुब्बलक्ष्मीः। उत्तमम्। का सौचिका? एषा सौचिका। कस्याः नाम सुवर्णा? एतस्याः नाम सुवर्णा। उत्तमम्। का पाचिका? एषा पाचिका। कस्याः नाम उमा? एतस्याः नाम उमा। उत्तमम्। का शिक्षिका? एषा शिक्षिका। कस्याः नाम चन्दना? एतस्याः नाम चन्दना। उत्तमम्। का नर्तकी? एषा नर्तकी। कस्याः नाम पार्वती? एतस्याः नाम पार्वती। का वैद्या? एषा वैद्या। कस्याः नाम गौरी? एतस्याः नाम गौरी। उत्तमम्। बालिका। एतस्याः नेत्रं। कस्याः नेत्रम्? एतस्याः नेत्रम्। उत्तमम्। कस्याः स्यूतः? एतस्याः स्यूतः। एतस्याः स्थालिका। प्रश्नः? कस्याः स्थालिका? उत्तमम्, उत्तमम्। एतस्याः कलशः। कस्याः कलशः? उत्तमम्। एतस्याः विमानम्। कस्याः विमानम्? उत्तमम्। एतस्याः महानौका। कस्याः महानौका? उत्तमम्। एतस्याः द्रोणी। कस्याः द्रोणी? उत्तमम्। एतस्याः आसन्दः। कस्याः आसन्दः? उत्तमम्। एतस्याः कस्याः। एतस्याः कस्याः। उत्तमम्। सा बालिका कस्याः नाम राधा? तस्याः नाम राधा। कस्याः नाम झांसी लक्ष्मीबाई? एतस्याः नाम झांसी लक्ष्मीबाई। उत्तमम्।